अस्माभिः विशिष्टं व्याख्यानं परिकल्प्यते। सर्वस्य लोचनं शास्त्रं यस्य नास्त्यन्ध एवशा नेत्रोन्मीलनाय परमार्थाय शास्त्राचर्या निश्चीयते। अद्य प्रधाने च कृतो यत्नः फलवान् भवति इत्यमुं विषयमधिकृत्य मुखं व्याकरणं स्मृतम् इति विषयमाश्रित्य व्याख्यानं जायते। तत्र सद्विद्या प्राप्तये निरताः नेतृत्व निपुणाः विद्याकान्तार विचारिणाः महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयस्य मान्याः कुलपतिवर्याः प्रोफेसर विजय कुमार सीजी महोदयाः सभायाः आध्यक्ष्यं निर्वहन्तः लसन्ति। अहं कामये अनुमतिं प्राप्तये निवेदये अनुज्ञां प्राप्तुमिच्छामि। कार्यक्रमस्य आरम्भाय अस्तु कस्यापि कार्यक्रमस्य आरम्भाय वयं मंगलाचरणम् अनुष्ठामः। अत्र मंगलाचरणार्थम् अस्मदीयाः वैदिकाः आचार्याः डॉक्टर पतंजलि कुमार पांडेय महाभागाः विराजन्ते। अहं निवेदये कि वैदिक मंगलाचरणेन कार्यक्रमस्य आरम्भं कुर्वन्तु। वैदिक मंगलाचरणार्थं डॉक्टर पतंजलि पांडेय महाभागाः। हरि ओम पावकानाः सरस्वती बाजी भिर्वाजिनीवाति यज्ञं वष्टुधिया वसुः महो अर्णाः सरस्वती पराचे कायति केतुना धियो विषवाभिराजति चोदयित्रीषु नरेतानां चेतन्ति सुमतीनां मां यज्ञन्दाधि सरस्वती। हरि ओम। श्रुतेरिवार्थं स्मृतिरन्वगच्छत् इत्युक्तं महाकवि कालिदासेन। तत्र पौराणिक मंगलाचरणार्थम् अहं श्री अमित शर्माणम् आहवे। श्री अमित शर्मा अस्मदीयः व्याकरण विभागस्य आचार्यः वर्तते। अमित शर्मा जी। क्या लगा दो फोन। अमित शर्मा जी। श्री कृष्णाय नमः। श्री महाकालाय नमः। विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधर स्वधाम्ना अन्याश्च हस्तचरण श्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं। प्राणान्नमो भगवते पुरुषाय तुभ्यं। धन्यवादः। सादरम्। हरि ओम। श्रूयते। अनन्तरम् अस्मदीया परंपरा वर्तते। परंपरायाम् अस्यां वेद व्याकरण विभागस्य आचार्याः डॉक्टर पतंजलि पांडेय महाभागाः ताः निवेद्यन्ते यद् भवन्तः वाक्पुष्पैः अतिथीनां जनानां
स्वागतं कुर्वन्तु। पतंजलि पांडेय महाभागाः। नमः सभाभ्यः सभापतिभ्यश्च। महर्षि पाणिनि संस्कृत वैश्विक वैदिक विश्वविद्यालय द्वारा गणेशोत्सवान्तर्गते आयोज्यमान मुखं व्याकरणं स्मृतम् इति विषयम् अवलम्ब्य आयोज्यमान व्याख्यान कार्यक्रमस्य अध्यक्षपदम् अलङ्कुर्वाणः अस्माकं कुलपतयः मान्याः आदरणीयाः प्रोफेसर विजय कुमार सीजी महाभागाः अध्यक्ष महोदयानां प्रणमामि स्वागतञ्च व्याहरामि। तथा च अस्य व्याख्यान कार्यक्रमस्य प्राणभूताः सारभूताः मुख्यवक्तारः राष्ट्रीय संस्कृत विश्वविद्यालयस्य विभागाध्यक्षाः डॉक्टर पंकज व्यास महोदयाः अत्र विराजन्ते। तेषां प्रणामाञ्जलिं समर्प्य स्वागतं कुर्मः। संस्कृत ज्ञान विज्ञान संवर्धन केन्द्रस्य निर्देशक महोदयाः प्रोफेसर मनमोहन उपाध्यायवर्याणां प्रणम्य स्वागतं करोमि। विभागाध्यक्ष महोदयः डॉक्टर तुलसीदास बरुहा महाभागानां अपि स्वागतं करोमि। तथा च विश्वविद्यालयस्य ये प्राध्यापकाः आचार्याः वर्तन्ते तेषां स्वागतं करोमि। महाविद्यालयात् सम्पृक्ताः प्राचार्याः आचार्याः सन्ति, तेषां कृते स्वागतं व्याहरामि। अन्ये च अंतर्जाल माध्यमेन सम्पृक्ताः कर्मचारिणां छात्राः भ्रातराः भगिन्यश्च तेषामपि स्वागतं व्याहरामि। भवन्तः अस्य कार्यक्रमस्य व्याख्यानस्य वाग्रसपानं कुर्वन्तु इति धन्यवादः। स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। तर्हि वाङ्मयं तपः अपि वर्तते और आनन्दः अपि वर्तते। एतेन आनन्दोऽपि वर्धते। अचिरादेव वयं तत्र प्रार्थयामहे श्रीमन्तं अतिथि महोदयं मुख्यातिथि महोदयं डॉक्टर पंकज व्यास महोदयं अहं निवेदये भवन्तः विशिष्ट व्याख्येन अस्मान् उपकुर्वन्तु। श्री गुरुभ्यो नमः। ध्वनिः श्रूयते वा? आचार्य जी एक मिनट। श्रूयते। तत्र वीडियो तावत् स्टार्ट् भवति, इतः आरब्धुं न शक्यते इति। कर्तुं शक्यते एकवारं शक्यते भवान् वीडियो अस्माकं शक्यते। विनोद जी भवान् पश्यतु। अस्तु अस्तु। यजमानेन निरुद्धम् इति अत्र प्रदर्शयति। यू कैन नॉट स्टार्ट योर वीडियो बिकॉज़ ओके। व्यास जी एक बार आप बाहर जाके पुनः अंदर। हाँ जायते। श्री गुरुभ्यो नमः। ओम नमः पाणिनि कात्यायन पतंजलिभ्यो शब्द विद्या संप्रदाय कर्तृभ्यो नमो महद्भ्यो गुरुभ्यो षट्भ्यो नमो नमः। विश्वेशं सच्चिदानंदं वंदेहं योऽखिलं जगत् शरीकर्ति बरीभर्ति संजरी हर्ति लीलया। इदानीं आदौ तावत् महतः आनन्दस्य अयं विषयः वर्तते यद् अत्र अमुष्मिन् कार्यक्रमे अहं विशिष्टव्याख्यानाय आहूतः। तत्र आदौ तावत् ज्येष्ठाः प्रणम्याः इति अस्माकं सम्प्रदायः। तस्मात् अस्य कार्यक्रमस्य अध्यक्षवर्याः कुलपतिवर्याः तत्र कुलपतयः सीजी विजयकुमार महाशयाः अस्मत् अत्यन्त तत्र अस्मासु प्रीतिं सर्वदा प्रसारयन्तः प्राक् परिचिताः अपि सन्ति। यदा एते नागपुरे आसन्, अतः आदौ एतेषां चरणारविन्दयोः मम सादरं तत्र प्रणतिः समर्प्य, अन्ये च अत्र विभागाध्यक्षाः व्याकरणविभागाध्यक्षाः व्याकरणविभागे एव कार्यं कुर्वाणाः
अखिलेश कुमार द्विवेदी महाभागाः अस्मद्मित्रमणयः, अन्ये च भार्गव उपेन्द्रादयः येपि अस्माकं मित्रमणयः सन्ति, अन्ये च अध्यापकाः छात्राश्च तत्र ये श्रोतारः सर्वेपि सर्वानपि अभिवन्द्य युगपदेव कार्यक्रमस्य आरम्भः कर्तव्यः इति अत्र अहम् आदिष्टः। तदनुसारेण विषयः वर्तते मुखं व्याकरणं स्मृतमिति। अमुं विषयं आश्रित्य यथामति यथा समयं यथा कामं तत्र प्रतिपादयितुम् ईहे। तत्र पूर्वं तावत् उक्तमासीत् अखिलेश द्विवेदी वर्येण, नाम अत्र केचन सामान्य जनसामान्याः अपि अस्मिन् तावत् कार्यक्रमे उपस्थिताः भवन्ति, अतः तस्मात् मध्ये मध्ये संस्कृतं हिन्द्यां वा तत्र वक्तुं शक्यते इति। अतः आरम्भे इदानीं तत्र आदौ एव विज्ञापयितुम् इच्छामि, मूलस्रोतः यद्वर्तते तत्तावत् संस्कृते उक्त्वा तस्य अनुवादः संस्कृतेन क्रियते। यतोहि अस्माकं मुख्यं लक्ष्यम् इदानीं वर्तते संस्कृतं जनभाषा स्यात्, तत्रापि संस्कृते व्याकरणस्य महन्महत्त्वं वर्तते। तस्मात् व्याकरणस्य महत्त्वम् अङ्गीकृत्यैव व्याकरणं सर्वैरपि अध्येतव्यम् इत्यत्र महाभाष्यकारैः यद्यपि उक्तं, तादृशं शास्त्रीयप्रमाणं प्रयोजनादिकं सम्यक् तत्र विवृत्य ततः परं कानिचन लौकिक उदाहरणानि यानि प्रासंगिकानि सन्ति तानि अपि अत्र प्रस्तोतुम् अभिलषामि। अतः प्रकृतविषयः वर्तते मुखं व्याकरणं स्मृतं। तत्र पाणिनीयशिक्षायां श्लोकद्वयम् आगच्छति, कारिकाद्वयं। छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ पठ्यते, ज्योतिषामयनं चक्षुर्निरुक्तं श्रोत्रमुच्यते, शिक्षाघ्राणं तु वेदस्य मुखं व्याकरणं स्मृते, तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते इति। तत्र शिक्षा, व्याकरणं, छन्दः, कल्पः, ज्योतिषं, निरुक्तम् इमानि षडङ्गानि वर्तन्ते वेदस्य। यतोहि भवन्तः जानन्ति वेदे एव, नाम वेदेषु एव चत्वारः वेदाः सन्ति। तत्र एकश्रुतानुमित्य अस्माभिः वेदः इत्यपि वक्तुं शक्यते। अतः वेदेषु एव सर्वोऽपि ज्ञानराशिः समाहितः वर्तते। तस्मात् वेदस्य अध्ययनम् इत्युक्ते तथा सुकरं न भवति व्याकरणमन्तर। अतः मुखं व्याकरणं स्मृतम् इत्युक्तं। तत्र षडङ्गानि वर्तन्ते, शिक्षा, व्याकरणम् इत्यादिकं। तत्र यथा मुखस्य प्राधान्यं शरीरे भवति तद्वदेव व्याकरणस्य मुख्यत्वं तत्र प्रत्यपादि महर्षिणा पाणिनिना। अत एव भाष्यकारेण पतञ्जलिना अपि रक्षोः आगमलघुसन्देहाः प्रयोजनम् इत्यादि ब्रुवता भाष्यकारेण प्रधानञ्च षट्स्वङ्गेषु व्याकरणं तस्मादध्येयं व्याकरणं। यतोहि ब्राह्मणेन निष्कारणः षडङ्गो वेदो अध्येयोऽन्येयश्च प्रधानञ्च षट्स्वङ्गेषु व्याकरणं तस्मादध्येयं व्याकरणम् इति तत्र उक्तम्। अतः अनया रीत्या तत्र पश्यन्तु, तत्रापि इदानीं षड्यानि अङ्गानि वर्तन्ते। तेषु षट्सु अङ्गेषु इदानीं श्रोत्रं, घ्राणं, चक्षुः, मुखम्, एतत् नाम एतत् चतुष्टयं तत्र मुखम् इत्युक्ते एतत् अस्माकं दृश्यमानं वदनं यदुच्यते। तत्र चतुष्टयस्य तु तत्र परस्परं सम्बन्धः अस्ति एव। यथा तत्र शिक्षा विषये उच्यते स्वरवर्णाद्युच्चारणप्रकारः यत्र शिक्ष्यते सा शिक्षा इति। अथ शिक्षां व्याख्यास्यामः। तत्र व्याख्यास्यामः इत्यत्र पुनः तत्र वर्णस्य नाम स्वरवर्णाद्युच्चारणप्रकारः कथं भवति इत्यादिकं तत्र सर्वं विवृतम्। एते विषयाः अत्रापि भवन्ति, कुत्र व्याकरणे अपि। अतः यतोहि प्रथमं यत्र भाष्यकारेण किम् उक्तं, रक्षोः आगमलघुसन्देहाः प्रयोजनम् इत्युक्तं। व्याकरणाध्ययनस्य प्रयोजनेषु मुख्यप्रयोजनानि यानि सन्ति, तत्र मुख्यप्रयोजनानि यानि सन्ति तत्र रक्षा इत्युक्ते वेदार्थं, रक्षार्थं वेदानां
रक्षार्थं वेदानाम् अध्ययनं व्याकरणम् इत्युक्तं लोपागम वर्ण विकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति इति। तर्हि अनया रीत्या लोपागम वर्ण विकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति इत्यनेन पुनः तत्र अस्माभिः सम्बन्धः वर्णयितुं शक्यते। यथा तत्र निरुक्तं नाम किम् उक्तं? निरुक्तं श्रोत्रमुच्यते इत्युक्तं वेदाङ्गस्य वेदपुरुषस्य तत्र षट्सु अङ्गेषु निरुक्तं श्रोत्रमुच्यते। तत्र वर्णागमो वर्णविपर्ययश्च द्वौ चापरौ वर्णविकारनाशौ धातोस्तदर्थातिशयेन योगः तदुच्यते पंचविधं निरुक्तम् इत्युक्ते तत्रापि प्रकृतिप्रत्यय विभागः प्रातिशाख्येषु यथा विहितः तद्रीत्या यास्काचार्येण तत्र निरुक्ते एतत् सर्वं विवृतमस्ति। एवं तथैव शिक्षाघ्राणं तु वेद तत्र ज्योतिषामयनं चक्षु तत्रापि आगच्छामः। तत्र कथं सम्बन्धः ज्योतिषस्य भवन्तः कदाचित् पृच्छेयुः इत्युक्ते तत्र आचार्य लगधेन तथा उक्तं खलु वेदा हि कालानि पूर्वा विहिताश्च यज्ञाः तस्मादिदं कालविधानशास्त्रं यो ज्योतिषं वेद स वेद यज्ञं यतो हि यज्ञार्थम् अभिप्रवृत्ताः वेदाः तत्र कालनिश्चयः कर्तव्यः ज्योतिषशास्त्रेण। तर्हि कथञ्चित् परम्परा सम्बन्धेन वा तत्रापि इदं वक्तव्यं भवति। ज्योतिषस्य यथा वेदार्थमेव तत्रापि यतो मुहूर्तादिनिश्चयेनैव तत्र यज्ञाः प्रवर्तन्ते इत्यादिकमस्ति। तर्हि यथा तत्र व्याकरणस्य सम्बन्धः लोपागमवर्णविकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति। अतः एतादृशरीत्या यानि प्रयोजनानि उक्तानि तत्र षडङ्गेषु अपि परस्परसम्बन्धस्तु अस्ति एव। अनन्तरं परन्तु तत्र किमुक्तं मुखं व्याकरणं स्मृतं तत्र इदानीम् आगन्तव्यम् अस्माभिः। अतः मुखं व्याकरणं स्मृतम् इति यथा मुखस्य प्राधान्यं शरीरे भवति तथा वेदपुरुषस्यापि किमस्ति मुख्यत्वं कुत्र? वेदपुरुषस्य यद् व्याकरणं वेदाङ्गमस्ति तत्र मुख्यत्वम् इति तत्र महाभाष्यकारस्य वचनमपि तत्र एतदेव अभिव्यनक्ति। तर्हि रक्षा ऊहविषये पश्यन्तु भवन्तः। यदि भवताम् आज्ञा अस्ति चेत् इतः परं संस्कृतापेक्षया हिन्द्यां वा अथवा एवमेव प्रचलतु वा। यदि यतो हि सरलसंस्कृतेन एव मया प्रतिपाद्यते भवन्तः यथा सूचयन्ति तद्वत् अग्रे गम्यते। महोदय भवान् संस्कृतेनैव कथयतु। एवं किल? संस्कृतमस्ति सर्वे सरलमेव किल सर्वे अवगच्छन्ति किल? एवं तथा अतः मया सामान्यमेव प्रतिपाद्यते सामान्यसंस्कृतेन। अतः ऊहः इत्युक्ते ऊहः खल्वपि इति। तर्हि ऊहः तत्र कर्तव्यः इत्युक्ते सौर्यागविषये नाम प्रकृतियागः विकृतियागः इति मीमांसायां द्वेधा तत्र प्रक्रिया वर्तते। सा सर्वापि प्रक्रिया अत्र नास्पृश्यते अस्माभिः। इदानीं पश्यन्तु तत्र आग्नेययागः भवति प्रकृतियागः, सौरयागः विकृतियागः भवति। तस्मात् पश्यन्तु ऊहः इत्युक्ते इदानीं तत्र विभक्तीनां तत्र विपरिणामः इत्यादिकं कर्तव्यं चेत् तादृशविषये महाभाष्यकारेण प्रतिपादितं। किं प्रतिपादितम्? इदानीम् अग्नये त्वां दुष्टं निरवपामि इति एकः मन्त्रः अस्ति। तर्हि तदनुसारेण यदा तत्र प्रकृतिवद् विकृतिः कर्तव्या इति मीमांसायां नियमः। प्रकृतिवद् विकृतिः कर्तव्या इति मीमांसायां यः नियमः अस्ति तदनुसारेण यस्तु व्याकरणं न जानाति सः किं करिष्यति? अग्नये त्वां दुष्टं निरवपामि इति मन्त्रं यथा पठितवान्, मंत्रः यथा प्रस्तुतः तदनुसारेण अपरः तत्र सूर्यशब्दस्य इदानीं तत्र विनियोगः। तर्हि सूर्यशब्दस्य चतुर्थी तावत् चतुर्थ्येकवचने सूर्या, परन्तु कदाचित् सः भ्रान्त्या यस्तु अवैयाकरणः व्याकरणं न जानाति, व्याकरणस्य मुख्यत्वम् इदानीं मुखं व्याकरणं स्मृतम् इत्यस्ति, अतः तदस्माभिः प्रतिपाद्यते। यस्तु व्याकरणं न जानाति तर्हि किं कुर्यात्? अग्नये इतिवत् कदाचित् सूर्यये इति अनिष्टं वा प्रयुञ्जीत। तस्मात् अत्रापि ऊहः कर्तव्यः इत्यादि रीत्या भाष्यकारेण द्वितीयं प्रयोजनं प्रयुक्तं। तत्र प्रतिपादितः ऊहः आगमः। आगमः खल्वपि ब्राह्मणेन निष्कारणः षडङ्गो वेदो अध्येयो ज्ञेयस्य इत्यादि रीत्या तत्तु उक्तमेव। प्रधानं च षट्सु अङ्गेषु व्याकरणं, षट्सु अपि अङ्गेषु व्याकरणं प्रधानं भवति, अतः अध्येयं व्याकरणम् इत्युक्तं। रक्षा उह आगम लघु इति लघ्वसन्देहाः प्रयोजनम् इत्यस्ति किल, तत्र लघु इति। तत्र लघु इत्यत्र किम् उक्तं? लघ्वर्थं च अध्येयं व्याकरणम् इत्युक्तं।
तर्हि लघ्वर्तन् नाम किं, कीदृशं लाघवम् इति भवद्भिः एका परिभाषा श्रुता स्यात्, प्रसिद्धैव वर्तते व्याकरणनिकाये। अर्धमात्रा लाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः। लाघवाय हि इदं शास्त्रं प्रवृत्तम्। अतएव यदा आरभ्य पाणिनीय व्याकरणम् आविर्भूतं ततः प्रभृति इन्द्रश्चान्द्रश्काशिकृत्व इत्यादि आपिशलिशाकटायन इत्यादि अष्टौ वैयाकरणाः ये प्राक्तनाः आसन्, तेषां शनैः शनैः इंद्र व्याकरणं चान्द्र व्याकरणम् इत्यादीनां तावत् कीर्तिः तावत् धवलिता, नाम सा तावत् तिरोहिता भवति। कुतः तत्र तिरोभावं गता इत्युक्ते, एतानि व्याकरणानि गतानि इत्युक्ते पाणिनी व्याकरणं लघ्वर्थं प्रवृत्तं। किञ्च तानि पूर्वतनानि व्याकरणानि कदाचित् केवलं तत्र प्रातिशाख्यविषये नाम वैदिकम् आश्रित्य एव प्रवर्तन्ते स्म। अपराणि सारस्वतकातन्त्रादीनि लौकिकम् आश्रित्य पाणिनी व्याकरणं तु उभयविधं तथा। तस्मात् किञ्च अत्र बहु नाम प्रत्याहारादि यादृशी कल्पना अत्र वर्तते, तेन महता लाघवेन अत्र पाणिनिना इदं शास्त्रं प्रणीतं। तत्र भाष्यकाराः कथयन्ति लघ्वर्थञ्च अध्येयं व्याकरणं ब्राह्मणेन अवश्यं शब्दाः ज्ञेयाः इत्युक्तं। तर्हि ब्राह्मणेन अवश्यं शब्दाः ज्ञेयाः, न च अन्तरेण व्याकरणं लघुनोपायेन शब्दाः शक्याः ज्ञातुम् इति पश्पशान्निके भाष्यकारः ब्रवीति। तस्य किं तात्पर्यम् इदानीं पश्यन्तु। यदि कश्चन छात्रः अध्यापकस्य सविधे गच्छति, गत्वा पृच्छति आचार्य मह्यं तत्र शब्दपारायणं पाठय इत्युक्ते, तदानीं तत्र क्लेशः किं तावत् प्रतिपदपाठः कर्तव्यो वा अथवा लघुना उपायेन कथं वा वक्तुं शक्यते येन सर्वेषामपि शब्दानां तस्य ज्ञानं स्यात्। इदानीम् अस्माभिः रामशब्दस्य प्रक्रिया पठ्यते। एकः रामशब्दः ज्ञातश्चेत् यथा तत्र सिद्धान्तकौमुदीकारः लिखति रामशब्दप्रक्रियां समाप्य एवं बालमुकुन्दादयः इति, नाम यथा रामशब्दः अस्माभिः साधितः सप्तसु विभक्तिषु, तद्वत् बालमुकुन्दकृष्ण इत्यादि शब्दाः अपि अस्माभिः साधयितुं शक्यन्ते। तत्र रोचकः एकः प्रसङ्गः भाष्ये एव महाभाष्ये एव तत्र वर्तते। यथा किं शब्दोपदेशः कर्तव्यः उत अपशब्दोपदेशः, तत्र प्रसङ्गात् इदानीं तदपि आगच्छति अत्र, यतोहि शब्दपारायणविषये अस्ति खलु लघुना उपायः। अतः तत्र शब्दोपदेशः कर्तव्यः उत अपशब्दोपदेशः इति प्रश्ने शब्दोपदेशः एव कर्तव्यः लघुत्वात् इति। यतोहि एकैकस्यापि शब्दस्य बहवः अपशब्दाः भवन्ति, अपभ्रंशाः भवन्ति इत्युक्तं। तस्मात् तत्र प्रसङ्गं कथयति, यदि तत्र प्रतिपदपाठः कर्तव्यः तर्हि प्रतिपदपाठे कथं वा अस्माभिः ज्ञातुं शक्यते, कियान् वा समयः गच्छति इत्युक्ते तत्र भाष्यकाराः कथयन्ति, एवं हि श्रूयते बृहस्पतिरिन्द्राय दिव्यं वर्षसहस्रं प्रतिपदोक्तानां शब्दानां शब्दपारायणं प्रोवाच न च अन्तं जगाम। तत्र बृहस्पतिश्च प्रवक्ता इन्द्रश्च अध्येता, दिव्यं वर्षसहस्रकालं वर्षसहस्रम् अध्ययनकालः न च अन्तं जगाम, किं पुनरद्यत्वे यः सर्वथा चिरं जीवति वर्षशतं जीवति इति। अतः तत्र पश्यन्तु, इदानीं तत्र तात्पर्यमस्ति, प्रतिपद शब्द नाम शब्दाः अनन्ताः सन्ति लोके, किञ्च व्याकरणे तु तादृशमस्ति सामर्थ्यं यत् अनेके शब्दाः अस्माभिः तत्र प्रकृतिप्रत्ययः नाम तद्धितप्रत्ययाः वा कृत्प्रत्ययाः वा योज्यन्ते चेत् नूतनाः शब्दाः अस्माभिः कर्तुं शक्यन्ते। नूतनाः शब्दाः इत्यनेन शब्दनित्यताहानिः मया नोच्यते, नाम शब्दाः सिद्धाः, तेषां व्याक्रिया अस्माभिः क्रियते तावदेव। अनेन अयं प्रत्ययः युज्यते चेत् अयं शब्दः निष्पद्यते, अस्मात् शब्दात् पुनः अयं तद्धितप्रत्ययः भवति चेत् शब्दान्तरस्य उत्पत्तिः इत्यादि रीत्या अस्माभिः वक्तुं शक्यते इति। तत्र पश्यन्तु, दिव्य वर्षसहस्र अध्ययनकाल इत्युक्तं खलु, दिव्यं वर्षसहस्र अध्ययनकालः। तत्र इदानीं षण्मासाः उत्तरायणस्य भवन्ति, षण्मासाः दक्षिणायनस्य। तत्र उत्तरायणस्य षण्मासाः ब्रह्मणः तत् एकं दिनं, षण्मासाः दक्षिणायनस्य ते तावत् भवन्ति रात्रिः देवानां। तर्हि एवं 30 दिनात्मकः मासः इति खलु उच्यते। तर्हि
एवं 30 दिनानि इत्युक्ते 30 वर्षाणि मानववर्षाणाम् एकः देवमासः भवति। 12 देवमासाः इति योज्यन्ते चेत् 6,300 360 इयर्स् मानवानां यानि भवन्ति तत् एकं दिव्यवर्षं भवति ब्रह्मणः। तर्हि तत्र एकं दिव्यवर्षस्यैव 360 इयर्स्, तर्हि तत्र तु कथमस्ति दिव्यं वर्षसहस्रम् अध्ययनकालः इत्युक्ते तत्र इन्द्रः अध्येता बृहस्पति प्रवक्ता तथापि एकस्य शब्दस्यैव पारायणं तथा न समाप्तं। नाम एकस्य इत्युक्ते एकविधशब्दस्य नाम अकारान्तस्य वा तादृशरीत्या। तर्हि इदानीम् अकारान्तस्य शब्दस्य अकारान्तशब्दाः सन्ति, तर्हि एकस्य अकारान्तशब्दस्य अस्माभिः प्रक्रिया वक्तव्या यथा रामस्य कृष्णस्य मुकुन्दस्य बालस्य कियत्पर्यन्तं। तस्मात् एतादृशलाघवं हि व्याकरणे वर्तते। यस्तु अध्यापकः एतादृशरीत्या लाघवम् आश्रित्य व्याकरणं पाठयेत् तस्य सविधे एव शिष्याः तम् उपश्लिष्य तस्य सविधे गच्छन्ति इति तात्पर्यं। तत्र लघ्वर्थं च अध्येयं व्याकरणम् इत्यत्र असन्देहः इत्यत्र पठतिम् आग्निं वारुणीं इत्युक्तम्। तत्र पश्यन्तु असन्देहार्थमपि व्याकरणम् अध्येयं, यतोहि अत्रापि वेदसम्बन्धः वर्तते। स्थूलप्रशतीमाग्नि वारुणीम् अनड्वाहिम् आलभेत इत्यत्र स्थूलप्रशती शब्दः वर्तते। तत्र स्थूलप्रशती शब्दे तावत् इदानीं द्विविधसमासः क्रियते अस्माभिः। कथं स्थूलानि प्रशन्त्याः, प्रशन्ति इत्युक्ते बिन्दूनि एवम् उच्यन्ते। स्थूलानि प्रशन्ति यस्याः सा स्थूलप्रशती इति वा, अथवा स्थूला च असौ प्रशति नाम प्रषद्वती या गौः वर्तते यस्याः शरीरे बिन्दवः सन्ति सा स्थूला गौः इति वा किं तत्र अध्यवसेयम् इति। कुत्र निश्चयः इत्युक्ते तत्र बहुव्रीण तात्पर्यम् इति एतादृशरीत्या लौकिकप्रयोजनानि तत्र महाभाष्यकारेण शास्त्रीयप्रयोजनानि उक्तानि। एवमेव अग्रे यदि गच्छामः मुखं व्याकरणं स्मृतम् इति किल। किमर्थं व्याकरणस्य प्राधान्यम् इत्युक्ते अत्र सर्वत्रापि एवं द्रष्टव्यं। कानिचन लौकिक उदाहरणानि प्रसङ्गादिकम् अस्ति तदपि सूचयिष्यामि। इदानीं पश्यन्तु तत्रैव अग्रे गौणप्रयोजनेषु ते असुराः हेलयः हेलयः इति कुर्वन्तः परा बभूवुः तस्मात् ब्राह्मणेन नम्लेच्छितवै नापभाषितवै इत्यादि रीत्या उक्तं। नाम ते असुराः इत्यादिना किमुक्तं, ते असुराः देवासुरसङ्ग्रामे नाम तैः यागादिकं कृतम्, अनन्तरं यदा ते अभिचारयागं कुर्वन्ति तत्समये तैः हे अरयः इति वक्तव्ये अलयः अलयः इत्युक्तं। तेन तैः वर्णविकारेण किं जातं, ते पराबभूवुः। हेलयो हेलयो इति कुर्वन्तः पराबभूवुः इत्यादि रीत्या अस्माभिः अपशब्दस्य प्रयोगः न कर्तव्यः, साधुशब्दस्य एव प्रयोगः कर्तव्यः। तर्हि साधुशब्दस्य प्रयोगः कर्तव्यश्चेत् कथं व्याकरणमन्तरा साधुशब्दस्य ज्ञानं भवितुं नार्हति। एवमेव अग्रे एकः प्रसङ्गः आगच्छति, तत्र दुष्टशब्दः इति प्रयोजने अपि तथा ते सुराः दुष्टशब्द इति द्वितीय गौणप्रयोजने अपि एका कथा वर्तते। दुष्टशब्द स्वरतो वर्णतो वा मिथ्याप्रयुक्तो न तमर्थमाह स वाग्वज्रो यजमानं हि नस्ति यथेन्द्रशत्रुः स्वरतोपराधात् इति। स्वरतः तेन स्वरविषयकः अपराधः कृतः तावता यजमानः एव मृतः इति। कः सः प्रसङ्गः इत्युक्ते, त्वष्टा इति कश्चन आसीत्। त्वष्टुः पुत्रः विश्वरूपः, तम् इन्द्रः हतवान्। तदानीम् इन्द्रस्य वधः कर्तव्यः इत्येतदर्थम् अभिचारयागः आरब्धः केन, त्वष्ट्रा। तदानीं तेन यागे इन्द्रशत्रुर्वर्धस्व अनया रीत्या तेन तावत् किं कृतं, तत्र अभिचारयागे आहुतिः दत्ता। तत्र किं जातम्, इन्द्रशत्रुर्वर्धस्व इत्यत्र शत्रुशब्दः अत्र रिपुपर्यायः वैरी इति उच्यते खलु, तथा न, एनिमि इति न। शत्रुः इत्युक्ते शातयिता। इन्द्रस्य शातयिता वर्धस्व इति तेन यागः आरब्धः, परन्तु तेन बहुव्रीहिः समासः तत्र प्रयुक्तः। इन्द्रशब्दस्तु आद्युदात्तः, परन्तु तेन बहुव्रीहिः समासः प्रयुक्तः। तत्र किं जातं,
इन्द्रः शातयिता यस्य तर्हि इन्द्रः एव अस्य शातयिता भूत्वा तत्र अग्निः तथा प्रज्वलितः तेन त्वष्टा स्वयं मृतः इति। अतः यजमानमेव हतवान् स्वरतोपराधात् इति एतादृश प्रसङ्गः। अतः अस्माभिः प्रकृतिप्रत्ययविभागः वा भवतु समासः वा भवतु स्वरज्ञानं वा भवतु एतत् सर्वम् अपि व्याकरणं विना ज्ञातुं न शक्यते। अतः व्याकरणस्य मुख्यत्वम् अस्ति इत्यत्र तात्पर्यं। तत्र पुराणे सा कथा वर्तते इति तात्पर्यं तत्र महाभाष्यकारस्य नास्ति। व्याकरणस्य मुख्यत्वम् एतादृशमस्ति इति एतादृशरीत्या वर्तते। अत एव भाष्यकारेण तत्र एकः पूर्वपरयो इति सूत्रे भाष्ये उक्तम् एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुग् भवति। एकः शब्दः इत्युक्तम्। एकः शब्दः इति उपलक्षणं नाम शब्दः यदि अस्माभिः सम्यक् ज्ञातः अतएव ज्ञाने धर्म उत प्रयोगे इति भाष्यकृत तत्र यदा इदं वार्तिकम् आरब्धं ज्ञाने धर्म उत प्रयोग इति प्रश्ने ज्ञाने एव धर्मः तत्र ज्ञानपूर्वक प्रयोगः इति तत्र एकदेशी भाष्यम् इत्यादिकं तत्तु शास्त्रीय विषयः भवति। परन्तु सम्यक् ज्ञानमस्ति ततः परं तस्य प्रयोगोऽपि क्रियते तर्हि स्वर्गे लोके च कामधुग् भवति। अत एव तत्र इयं सा मोक्षमाणानाम् अजिह्वा राजपद्धतिः इति भर्तृहरिणा अपि उक्तं। नाम व्याकरण विद्या तादृशी वर्तते। अजिह्वा इत्युक्ते अकुटिला सरला पद्धतिः वर्तते यया पद्धत्या अस्माभिः साक्षात् मोक्षः प्राप्तुं शक्यते। अत एव तत्र दण्डिना अपि उक्तं शब्दं विना किं वा वर्तते लोके। शब्दशास्त्रं व्याकरणशास्त्रम्। अतः शब्दं विना किं वा वर्तते। इदमन्धतमः प्रश्नं जायेत भुवनत्रयं यदि शब्दाः वयं ज्योतिः आसंसारं न दीप्यते। एतादृशी रीत्या तत्र यस्य महत्त्वं प्रत्यपादि। इदानीम् एते सर्वेपि विषयाः मया उक्ताः तत्र नाम शास्त्रे एतत् सर्वम् आगतं तेन व्याकरणस्य महत्त्वं प्रतिपादितं भवति। इदानीं किञ्चित् लौकिकमपि भवतां सौकर्याय तेन भवद्भिः ज्ञातुं शक्यते। व्याकरणविद्या इयं यद्यपि कष्टं व्याकरणम् इति कथयन्ति कष्टं व्याकरणम् इति नास्ति भोः। व्याकरणस्य महत्त्वं वर्तते। एतद् विना अस्माभिः एकस्य वाक्यस्य प्रयोगः कर्तुं न शक्यते। तर्हि भवताम् आक्षेपः स्यात् किं तत्र लोके सर्वेपि व्याकरणं पठन्तः एव भाषन्ते वा इत्युक्ते लौकिकी काचित् प्रक्रिया वर्तते सहज भाषा प्रक्रिया इत्युच्यते। तया प्रक्रियया श्रुत्वा शक्तिग्रहं कृत्वा यथा शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्यव्यवहारतश्च वाक्यस्य शेषाद्विवृतिर्वदन्ति सान्निध्यत सिद्धपदस्य वृत्ताः इति वृद्धोक्तवार्ति नाम कारिकायामपि व्याकरणस्य आदिमम् उक्तम्। शक्तिग्रहं व्याकरणोपमानात् शक्तिग्रहं व्याकरणेन भवति इति। अतः व्यवहारेण यद्यपि बालः कश्चित् गां नय गाम् आनय घटं नय घटम् आनय इति आवाप उद्वापाभ्याम् आवापः उद्वापः इत्युक्ते त्यागः स्वीकारश्च इत्यादिकं भवति। आवापः स्वीकारः उद्वापः त्यागः इति। यथा कदाचित् वृद्धः प्रयुङ्क्ते किं गाम् आनय इति तदानीं गाम् आनय इति श्रुत्वा बालः किं करोति ओ कश्चन गाम् आनयति। अनन्तरं घटं नय इति तत्र अयं पश्यति ओ पूर्वम् आनय इति उक्तं तदानीम् आनीतवान् नय इत्युक्ते नयितवान्। तदानीम् अश्वम् आनय इति कथयति चेत् ओ गौशब्दस्य सः अर्थः अत्र तु घटः नीतः इत्यादि रीत्या सः आवाप उद्वापाभ्यां यद्यपि जानाति तथापि शास्त्रं विना तु कथम् एषा प्रक्रिया प्रचलति इति तु सः ज्ञातुं न प्रभवति। व्यवहारेण जानाति सः अन्यविषयः। अतः भवतां यदि आक्षेपः स्यात् किं शास्त्रेण इत्युक्ते स्वयं भाष्यकारः तत्रापि ब्रवीति शास्त्रेण धर्मनियमः साधुभिर्भाषितव्यं नासाधुभिः इत्यादि रीत्या। अतः शास्त्रं किं करोति नियमयति अस्माभिः एवमेव वक्तव्यम् अस्मिन् अर्थे अयं शब्दः साधुः इत्यादि रीत्या तत्र व्याकरणस्य महत्त्वं वरीवर्ति। अस्तु एतत् सर्वं तु अस्माभिः शास्त्रीयं चर्चितं। किञ्चित् कानिचन रोचकानि उद्धरणानि अपि इदानीं प्रस्तूयन्ते। यथा तत्र एकं तु भवद्भिः श्रुतमेव स्यात् असकृत् श्रूयते किं तत्र यद्यपि बहुनाधीशे तथापि पठपुत्र व्याकरणं
सकल तत्र यद्यपि बहु स्वजन स्वजनो मा भूत् सकलं शकलं सकृत् शकृत् इति यद्यपि बहु नाधीशे भवता बहु नाधीयते चेदपि चिंता नास्ति हे पुत्र त्वं न पठसि अधिकं चेदपि चिंता नास्ति परन्तु तथापि पठपुत्र व्याकरणम् इत्युक्तम् तथापि व्याकरणं तु भवता अवश्यम् अध्येतव्यं कुतः स्वजनः श्वजनो मा भूत् पश्यन्तु मंत्र उच्चारणादि नाम तत्र शिक्षायाम् उक्तं खलु स्वर उच्चारणादिकं तत्र उच्चारणम् इत्युक्ते इदानीं सकारः दन्त्यसकारः वा तालव्ये शकारो वा मूर्धन्ये शकारो वा प्रयोक्तव्यः इति भेदः अस्ति खलु तर्हि कदाचित् स्वजनः श्वजनो स्वजनं श्वजनत्वेन यदि सः व्यवहरति अहं तु स्वजनान् आह्वयामि इति कथयति चेत् स्वजन इत्यस्य तु आत्मीयः इति अर्थः भवति श्व इत्युक्ते श्व नाम पुत्रः तर्हि अर्थस्यैव विपरिणामः भवति अनर्थः भवति अतः स्वजनः श्वजनो मा भूत् सकलं शकलम् इदानीं सकलमपि मया गृहीतम् इत्यर्थे कश्चित् शकलम् इति प्रयुङ्क्ते इति मन्यतां तर्हि किं भवति शकलम् इत्युक्ते एकः भागः अर्धांशो वा कश्चन अंशः इति वा एकदेशः तर्हि सकलं गृहीतं शकलं गृहीतम् इत्युक्ते एकदेशः तत्र भवति 10% 20% इति वा वक्तुं शक्यते सकलं शकलं सकृत् शकृत् यदि कश्चित् कथयति अयं तु सकृत् भुङ्क्ते कश्चित् वेदवृत्ति वर्तते स तु सकृत् भुङ्क्ते नाम एकवारमेव भोजनं करोति परन्तु तस्य विषये यदि केनचित् प्रयुज्यते अयं तु शकृत् भुङ्क्ते इत्युक्ते मलम् इत्यर्थः अन्यथा नाम सर्वात्मना उतरां तत्र विपरीतार्थः एव भवति अनिष्टार्थः भवति अतः व्याकरणं तत्र अध्येतव्यम् इति वर्तते अनन्तरं पूर्वं पुराकाले तावत् विवाहप्रसङ्गेऽपि व्याकरणं यः न जानाति यतोहि सर्वेषामपि शास्त्राणां मूलं किं व्याकरणम् इति वक्तुं शक्यते सर्वत्रापि शब्दराशिः खलु यत्किमपि शास्त्रं वा भवतु शब्दराशिं विना तस्य शास्त्रस्य प्रवृत्तिः नास्ति तर्हि शब्दाः कुत्र विविक्ताः व्याकरणशास्त्रे अतः व्याकरणं तु तेन अवश्यम् अध्येतव्यमेव शब्दशास्त्रे तावत् गतिः व्याकरणमन्तरा भवितुं नार्हति तर्हि तत्र एवं भवति स्म अनेन अन्यत् किमपि अधीतं वा न वा व्याकरणं किञ्चित् अधीतं न वा इति तत्र तावत् तत्त्वग्राहिणः अथवा ये ज्येष्ठाः भवन्ति स्म ते अवश्यं पश्यन्ति स्म तस्मिन् प्रसंगे एकः रोचकः श्लोकः वर्तते सुन्दरः श्लोकः अचीकमत् यो न जानाति वर्वै अजर्गा यो न जानाति तस्मै कन्या न दीयते नाम व्याकरणे कुत्रचित् केषाञ्चन शब्दानां प्रक्रिया दीर्घा प्रक्रिया वर्तते क्लिष्टा च भवति तत्र यथा अचीकमत् वर्वरी अजर्घा इति तर्हि एतेषु विषयेषु नाम सामान्यतया ते पंडिताः पृच्छन्ति स्म यः वरः भवति अथवा तत्र वरं द्रष्टुं गच्छन्ति चेत् किं भोः एदं ज्ञायते वा अस्य शब्दस्य प्रक्रिया ज्ञायते वा एवं अतः एतत् त्रयं तु प्रसिद्धमेव अन्यानि अपि उदाहरणानि सन्ति तत्र ते पृच्छन्ति अचीकमत् यो न जानाति तस्मै कन्या न दीयते तर्हि यदि तेन व्याकरणं सम्यक् अधीतं तर्हि अचीकमत वर्वरी अजर्घा इत्यादीनां सह सम्यक् वक्तुं शक्नुयात् प्रक्रियां तदानीं सः योग्यः इत्युक्ते शब्दविद्या तस्य जिह्वायाम् अस्ति चेत् कुत्रापि सः तत्र तात्पर्यं किं कन्या न दीयते इति न नाम अयम् उदरपूर्तिं कर्तुं शक्नुयात् यदि शब्दविद्या अस्य हस्तगता वर्तते चेत् इत्यत्र तात्पर्यं नाम मया या कन्या दीयते अस्मै सा तावत् तस्याः तावत् उदरपूर्तिः अनेन कर्तुं शक्यते अयं यदि सम्यक् व्याकरणं जानीयात् तर्हि छन्दश्शास्त्रं वा भवतु वेदमन्त्रादिकं वा यत्किमपि वा कृत्वा अयं कथञ्चित् वृत्तिं सम्पादयिष्यति जीविकां सम्पादयिष्यति इत्यर्थः अस्मिन्नेव प्रसङ्गे तत्र एकः गुरुः आसीत् पूर्वकाले गुरुकुलेषु एव विद्याभ्यसनाय छात्राः गच्छन्ति स्म तत्र एकस्य गुरोः उपाध्यायस्य कश्चन शिष्यः अतीव प्रियः शिष्यः यद्यद् वदति तत्तत् सर्वं गृह्णाति तथैव अतः तस्य प्रातिभं दृष्ट्वा गुरुः स्वपुत्रीम् उपदिदेश कथम् उपदिशति इत्युक्ते अरे
मम अयं शिष्यः अतीव योग्यः सुयोग्यः भवति, तव अनुरूपम् अनुगुणश्च वर्तते, अतः भवती अङ्गीकरोतु। तस्याः सविधे एनं वृणु इति कथयति। तर्हि सा पुत्री अपि वस्तुतः किं करोति स्म इत्युक्ते यदा तस्याः पिता नाम तेषां शिष्याणां गुरुः यदा पाठयति स्म सापि पार्श्वे स्थित्वा सर्वं शृणोति स्म। अतः सापि वैयाकरणी सञ्जाता, व्याकरणविदुषी सञ्जाता सा। अतः पितुः वाक्यं कथं वा निराकर्तुं शक्यते साक्षात्, अतः तया किञ्चित् रहस्यं तत्र प्रकटितं, यस्तावत् तस्याः पिता न जानाति स्म। कथम् इत्युक्ते तया उक्तम्, एकः श्लोकः उक्तः, यस्य षष्ठी चतुर्थी च विहस्य च विहाय च यस्याहं द्वितीया स्यात् द्वितीया स्यामहं कथम्। अत्र कथं तात्पर्यम् इत्युक्ते यस्य षष्ठी चतुर्थी च विहस्य च विहाय च। इदानीं पश्यन्तु, विपूर्वक हसधातोः त्वा इति कृत्वा तस्य स्थाने ल्यप् यदा क्रियते तदानीं विहस्य इति रूपं भवति, एवमेव विहाय इति। अतः विहस्य इत्युक्ते रामस्य यथा षष्ठी भवति तद्वत् विहस्य इति श्रुत्वा, नाम विपूर्वक हसधातु अयं ल्यबन्तं रूपमिदं भवति इति, अयं शब्दः ल्यबन्तः इति तथा अयं न जानाति भवतां शिष्यः, यद्यपि सुयोग्यः इति भवन्तः कथयन्ति हे पितरः, परन्तु विहस्य इति यस्य चतुर्थी नाम षष्ठी वर्तते, यथा रामस्य इति षष्ठी भवति विहस्य इति षष्ठी, एवमेव विहाय इति विपूर्वकः इति धातु। ततः पुनः ल्यप् प्रत्ययः क्रियते चेत् विहाय इति भवति, त्यक्त्वा इत्यस्मिन् अर्थे। तर्हि विहाय चतुर्थी, रामाय चतुर्थी भवति खलु, रामाय सूर्याय इति। तद्वत् अयं भवतां छात्रः विहाय इति श्रुत्वा तत्र चतुर्थी विभक्तिः वर्तते इति कथयति। अनन्तरम् अहं यस्याहं द्वितीया स्यात्, नाम अहम् इति शब्दः कथं वर्तते, प्रथमा विभक्तिः वर्तते खलु अस्मत् शब्दः, परन्तु रामं तत्र द्वितीया नाम रामम् इत्युक्ते मान्तं भवति, मकारान्तम् अस्ति इत्युक्ते हलन्तं, तदानीं द्वितीया भवति इति सः आपादयति। रामं वत् अहम् इत्युक्ते तत्रापि द्वितीया वर्तते। तत् सर्वं सा संगृह्य कथयति, यस्य षष्ठी चतुर्थी च विहस्य च विहाय च तस्याहं द्वितीया स्यात्, नाम अहम् इति शब्दः द्वितीया स्यात्, द्वितीयान्तः स्यात्, द्वितीया स्यात् इति द्वितीयान्तं, यस्य अहम् इति द्वितीयान्तं स्यात्, विहस्य षष्ठी स्यात्, विहाय इति चतुर्थी स्यात्, द्वितीया स्यामहं कथं, तस्य अहं द्वितीया कथं स्याम्, नाम तस्य तावत् नाम तस्य तादृश शिष्यस्य भवतां यः शिष्यः वर्तते तस्य द्वितीया नाम तस्य अर्धांगिनी रूपेण अहं कथं वा भवितुम् अर्हामि इति सा उक्तवती। अनेन किं ज्ञायते व्याकरणस्य महत्त्वं तदानीं कथम् आसीत् इत्यपि। एवमेव उज्जयिन्याम् अयं विश्वविद्यालयः वर्तते। तर्हि राजा भोजदेवस्य प्रसङ्गः कुतो न आनेयः इति स्वतः तत्र प्रसङ्गः आयाति। भोजदेवः धारानगरी इति उच्यते, इदानीं धार इति मध्यप्रदेशे वर्तते, उज्जयिन्याः समीपे एव भवति। तत्र राजधानी आसीत् राजा भोजदेवस्य। तस्य काले सर्वेपि जनाः संस्कृतभाषिणः तस्मिन् राज्ये आसन् इति। तर्हि तस्मिन् राज्ये सर्वेपि संस्कृतभाषाभाषिणः आसन् इति बहवः प्रसङ्गाः तत्र भोजप्रबन्धे वा अन्यत्र अन्यत्र लभ्यन्ते वाङ्मये। सम्बद्धः कश्चन प्रसङ्गः वर्तते, सः मध्ये गच्छति स्म। कथम् इत्युक्ते मध्ये गच्छति स्म नाम मम क्षेत्रे जनाः संस्कृतं भाषन्ते वा न वा, विद्वांसः सन्ति वा न वा इत्यादि द्रष्टुं तदानीम् एकस्मिन् दिने सः वनप्रदेशे गच्छन् आसीत्। मार्गे कश्चन अयं स्कन्धे नाम काष्ठखण्डानि स्वीकृत्य गच्छन् आसीत् एकः विप्रः। तस्य सविधे सः पृच्छति, भूरीभार भराक्रान्तः तव स्कन्धो न बाधति, भूरीभार भराक्रान्तः तव स्कन्धो न बाधति इति राज्ञा पृष्टे सति सः तु पामरः सामान्यः जनः भवति।
तथापि सः वदति तथा न बाधते राजन् यथा बाधति बाधते। तत्र बाधृधातुः आत्मनेपदे प्रयुज्यते। तत्र तथा न बाधते। भोः अयं भारः काष्ठखण्डानां यः भारः वर्तते तथा न बाधते राजन् यथा बाधति बाधते। भवता बाधति इति प्रयुक्तं। तत्र बाधति इति प्रयोगं श्रुत्वा मनसि यादृशी बाधा वर्तते तादृशी बाधा अनेन भारेण नास्ति। तर्हि पश्यन्तु व्याकरणं कीदृशम् आसीत्, कथं महत्त्वं तत्र आसीत्। एवमेव अन्येपि प्रसंगाः भाष्ये, नाम भाष्ये तावत् पश्यन्तु, महाभाष्ये एतादृश प्रसंगाः अन्येपि सन्ति। एकदा कश्चन नाम अजेर्व्यघ्नयपो इति सूत्रम् अस्ति द्वितीय अध्याये चतुर्थपादे 46 वा एवं षट्चत्वारिंशत्तमं सूत्रं भवति एवं। तत्र अजेर्व्यघ्नयपो इति सूत्रे कश्चन सारथी अनन्तरम् एकः वर्तते वैयाकरणः, उभयोः प्रसङ्गः एकः आगच्छति। तत्र सः पृच्छति सूतं प्रति किम् इत्युक्ते, कश्चन वैयाकरणः कोऽस्य रथस्य प्रवेता, नाम प्रवेता प्राजेता इत्यादि रीत्या तत्र सारथी शब्दे सव्येष्ठा इति सारथी इत्यस्मिन् अर्थे प्रयुज्यमानाः शब्दाः आसन्, परन्तु साधु शब्दः कः इत्यत्र तत्र तात्पर्यमस्ति तस्य भाष्यस्य। तर्हि कोऽस्य रथस्य प्रवेता इति पृष्टे सति तत्र प्रक्रियायां वयं न गच्छामः, अन्यथा तत्र प्रसङ्गस्य भङ्गः भवति। कोऽस्य रथस्य प्रवेता इति पृष्टे सति आयुष्मान् अहमस्मि प्राजिता अस्य रथस्य इति सः कथयति, अहमस्मि अस्य रथस्य प्राजिता इति। तदानीं सः प्राजिता इति प्रयोगः शास्त्रसम्मतः, प्रवेता इति प्रयोगः शास्त्रसम्मतः नास्ति। तदानीं सः वैयाकरणः क्रुद्धः भवति। क्रुद्धः सन् ओहो किम् अनेन दुष्कृतेन बाध्यामहे इति सः कथयति। अतः किमनेन दुरुतेन इति, नाम वस्तुतः तत्र दुःसूत सूत इत्युक्ते सारथी इति, तत् दुरुतेन इति सः कथयति। अनेन दुष्टसारथिना किम् अहं तत्र पीड्यमानः अस्मि, अयं किं जानाति इत्यादि किं तद्। अतः यदा तत् कथयति तदानीं पुनरपि सः तत्र कथयति, सूतः यः भवति, नाम तत्र प्रसङ्गः तथैव, तत्र भाष्यमेव पठामि। कोऽस्य रथस्य प्रवेता, सूताः आयुष्मान् अस्य रथस्य प्राजिता, आयुष्मान् अहमस्मि आयुष्मान् रथस्य प्राजिता। वैयाकरणः अपशब्द इति, अपशब्दः इति प्राप्ति सूतः कथयति, प्राप्तिज्ञो देवानां प्रियः न तु इष्टिज्ञः। देवानां प्रिय इति शब्दः मूर्ख इत्यस्मिन् विषये वर्तते। तत्र षष्ठ्याः अलुग् भवति, षष्ठ्या आक्रोशे इति सूत्रे तत्र षष्ठ्याः अलुग् भवति निन्दायां गम्यमानायाम्। अतः देवानां प्रियः इति वैयाकरणस्य कृते सः प्रयुङ्क्ते। प्राप्ति देवानां प्रियः न तु इष्टिज्ञः, भाष्यकारस्य इष्टिः कुत्र वर्तते इति भवान् न जानाति इत्यादि रीत्या कथिते सति सः क्रुद्धः भवति। तदानीं वैयाकरणः अहो खल्वनेन दुरुक्तेन बाध्यामहे। अतः सूतः कथयति न खलु वेयः सूतः, वेयतन्तुसन्तान इति धातुना न निष्पन्नः, अपि तु सूतः सुवतेरेव सूतः। सुवतेः कुत्सा प्रयुक्तव्या, यदि सुवधातुना भवता कुत्सा प्रयोक्तव्या तर्हि दुःसुतेन इति वक्तव्यं, न तु दुरुक्तेन इत्यादि रीत्या। तदानीं रथवाहः यः भवति सोऽपि तथा व्याकरणं जानाति स्म। अतः व्याकरणस्य तथा महत्त्वं तत्र वर्तते। अन्यः प्रसङ्गः, तर्हि अस्माकं मुख्यः विषयः मुखं व्याकरणं स्मृतं। तत्र व्याकरणस्य नाम एतेषु प्रसङ्गे तत् सर्वं तु व्याकरणे वर्तते। कुमारिलभट्टविषये भवन्तः जानन्ति, प्रभाकरमिश्रः महान्तः मीमांसकाः। तत्र कदाचित् कुमारिलभट्टप्रसङ्गम् इदानीं कथयामि, शास्त्रान्तरेपि कथं तस्य नाम व्याकरणस्य महत्त्वं जगीयते। यदा कुमारिलभट्टाः पाठयन्तः आसन्, सायङ्काले जाते एका पङ्क्तिः आसीत्, अत्र उक्तं तत्र तु नोक्तं तथापि द्विरुक्तं, तत्र तु नोक्तं तथापि द्विरुक्तं। तदा तस्य पुनः पुनः पठित्वापि
किमपि न स्फुरति। अत्रापि नोक्तम, यहाँ भी नहीं कहा, तत्र तु नोक्तम, वहां तो कहा ही नहीं, तथापि द्विरुक्तम, फिर भी 2 बार कहा इति तत्र तेषां समस्या जाता कुमारिलभट्टानां। पंक्तिः न स्फुरति किं तत्र वक्तव्यम् इति। अतः तत्रैव पाठम् अद्यतनं पाठम् अत्रैव समापयामः इत्युक्त्वा ते गताः। तदानीं प्रभाकरमिश्राः तेषां शिष्याः आगत्य कोमा इति भवति किल, तस्य वैशिष्ट्यं पश्यन्तु। कोमा कुत्र स्थाप्यते चेत् नाम सन्धिविच्छेदः कुत्र कर्तव्यः। संस्कृते एषा तावत् तादृशी परंपरा वर्तते। नाम शब्दानां यथा तत्र अपराधीन इत्युच्यते चेत् अपराधीन इत्यत्र श्लेषः क्रियते इति मन्यतां। श्लेषे अपि व्याकरणस्य तत्र महत्त्वम्। इदानीम् अपराधीन शब्दः वर्तते, तर्हि अपरस्य अधीन इति वा न पराधीनः अपराधीन इति वा। वयं तु अपराधीनाः, इदानीन्तनकाले वयं यदि कथयामः वयं तु अपराधीनाः वर्तामहे, तर्हि उभयथा वक्तुं शक्यते। अपराधीनाः इत्युक्ते वयं स्वतन्त्राः इत्यर्थः, परन्तु केषुचित् विषयेषु वयं न स्वतन्त्राः, तर्हि अपरस्य अधीनाः, सर्वकारस्य वा यद्वा। अतः तादृशरीत्या नागच्छति इति शब्दः वर्तते इति मन्यतां। तर्हि नागच्छति इत्यत्र त्रिधा संभावना वर्तते। न गच्छति, न आगच्छति, न गच्छति, न इत्युक्ते नृशब्दस्य प्रथमा, तर्हि न गच्छति इति वा, अथवा न आगच्छति नाम नरः आगच्छति इति वा इति त्रिधा वक्तुं शक्यते। तादृशरीत्या तत्र कुमारिलभट्टानां प्रसंगे पश्यन्तु, तत्र प्रभाकरमिश्रेण किं कृतम्, अत्र अपि न उक्तम् इति सन्धिविच्छेदः कृतः। अत्र अपि न उक्तं, तत्र तु न उक्तम्, अतः द्विरुक्तम्। तत्र 5 निमेषेषु अहं समापयामि। तत्र प्रसङ्गः अस्ति इति हेतोः झटिति कथयन्नस्मि रोचक प्रसङ्गान्। अत्र अपि न उक्तम्, अत्रापि नोक्तम् इत्यस्य अत्र अपि न उक्तं, तत्र तु न उक्तं, नाम तत्र अपि शब्देन उक्तम्, अत्र तु शब्देन उक्तम् इत्यर्थः। अतः द्विरुक्तम् इति तत्र समाहितम्। अत एव अग्रे गत्वा तत्र गुरुमतं, तत्र प्रभाकरमिश्राणां तत्र गुरुमतत्वेन अग्रे तावत् प्रशंसा आसीत्। अस्तु, एवमेव तत्र अन्नंभट्टस्य विषये एका लघ्वी कथा वर्तते। अन्नंभट्टः महान् नैयायिकः, तस्य व्याकरणे अपि महद्योगदानम् अस्ति। सम्पूर्ण महाभाष्ये तेन प्रदीपोद्योतनम् इति टीका लिखिता, अतः तस्यापि विषयः अत्र वक्तव्यः एव। अतः अन्ते तस्य उक्त्वा अहं वाग्व्यापारं विरमामि। तत्र किमित्युक्ते अन्नंभट्टस्य गृहं केचन आगताः पण्डिताः मेलितुं, नाम महान् नैयायिकः इति। तदानीं सायंकाले भोजनार्थं यदा तेन पत्न्याः सविधे उक्तं, किमुक्तं, दधिम् आनय इति उक्तं। दधिम् आनय, वस्तुतः दधि शब्दः नपुंसकलिङ्गे भवति। दधि इति प्रथमा द्वितीया उभयत्रापि तत्र दधिम् इति न भवति, तत्र स्वमोर् नपुंसकादिति लुक् भवति। तर्हि दधिम् आनय इति यदा प्रयुक्तं दधिमानय इति, तदानीम् उपहसितवन्तः पंडिताः। अरे अयं तु नैयायिकः, अस्माभिः तु अयं शास्त्रज्ञः इति मत्वा आगतम्, अनेन तु अन्यथा प्रयुक्तम्। तदानीं पत्नी उक्तवती, किं भवन्तः न जानन्ति, सम्यक् न श्रुतं भवद्भिः। मम पत्या किम् उक्तं, दधि मा आनय इति उक्तं। रात्रौ दधि न भुञ्जीत इति निषेधः वर्तते। अतः दधि मा आनय, अन्ते तत्र भोजनान्ते दधि इति उच्यते। भवन्तः दाक्षिणात्या, अतः भोजनान्ते दधि अवश्यं स्वीकर्तव्यं, परन्तु अत्र तु अस्माभिः इदानीं रात्रौ दधि न भोक्तव्यम् इति निषेधः अस्ति इति हेतोः मम पत्या उक्तं। तदानीं सः ग्लानिना सम्पृक्तः, नाम ओहो अद्य तु अहं रक्षितः मम पत्न्या, अग्रे मया सम्यक् व्याकरणम् अध्येतव्यम् इति कृत्वा तेन व्याकरणम् अधीत्य महाभाष्यस्य प्रदीपं यत्र कैयटस्य व्याख्यानमस्ति तदुपरि तेन उद्योतनम् इति टीकैव लिखिता। अनया रीत्या तत्र बहवः प्रसङ्गाः सन्ति येन तावत् मुखं व्याकरणं स्मृतम् इति यद् वचनमस्ति तदस्माभिः वक्तुं शक्यते। तत्र ईषदपि सन्देहः नास्ति। यथा शरीरे मुखस्य प्राधान्यं तद्वत् षडङ्गेषु सर्वासु अपि विद्यासु, यतोहि सर्वाः अपि विद्याः अथवा सर्वाण्यपि शास्त्राणि इदानीम् अस्माकं तत्र हस्ते वर्तन्ते इत्युक्ते, हस्ते इत्युक्ते तत्र पुस्तकरूपेण तत्र शब्दाः एव सन्ति। अतः शब्दब्रह्म विहाय नान्यत् किञ्चित् वर्तते जगति। अत एव शब्दब्रह्मणि निष्णातः परं ब्रह्मादि गच्छति इति महाभारते अपि उक्तं, भर्तृहरिणा प्रोक्तं। तस्मात् एतादृश शब्दब्रह्म नमस्कृत्य
यस्मात् कारणात् शब्दविद्यया अस्माकं सर्वेषामपि परमागतिः भवति। एतादृश शब्दब्रह्म नमस्कृत्य मुखं व्याकरणं स्मृतम् इत्येतस्मिन् विषये किञ्चित् वक्तुं मह्यम् अवकाशं कल्पितवन्तः अत्र भवतां विश्वविद्यालयस्य कुलपतयः तेषां मार्गनिर्देशानुसारं मया अत्र कश्चन विषयः यथामति प्रस्तुतः। अन्ये च ये ज्येष्ठाः अत्र श्रोतारः सर्वैरपि एतावत् पर्यन्तम् अयं जनः साक्षात्कृतः सोढः इति तत्र सर्वेषामपि धन्यवादान् सर्वेषां कृते अपि धन्यवादान् अर्पयित्वा विरमामि विस्तरात्। धन्यवादाः। नमस्कारः। सादरं नमांसि आचार्य जी। भवता शास्त्रीयं लौकिकं सोद्धरणं सोदाहरणं च सर्वं प्रतिपादितं। किं बहुना अर्थप्रवृत्ति तत्त्वानां शब्दा एव निबन्धनं तत्त्वावबोधा शब्दानां नास्ति व्याकरणात् धृते इति महर्षि भर्तृहरिणा उज्जैनी वास्तव्याः आसन् ते महर्षि भर्तृहरयः। तो तेन तैः लिखितम् अर्थप्रवृत्ति शब्द तत्त्वानां शब्दा एव निबन्धनम्। अथ अस्मदीयाः जो दैवज्ञाः अपि सन्ति अस्मिन् पटले, ते जानन्ति यो वेद वदनं सदनं हि सम्यक् ब्राह्म्या स वेदमपि वेद किमन्य शास्त्रम् यस्मादतः प्रथमे तदधीत विद्वान् शास्त्रान्तरस्य भवति श्रवणेधिकारी। भास्कराचार्येण उक्तम् श्रवणेधिकारी यदि भवितुम् अर्हति तद यदि इच्छति तर्हि व्याकरणं पठतु व्याकरणम् अधीयताम्। अस्तु, अस्मदीयाः विश्वविद्यालयस्य कुलपतिवर्याः आचार्याः श्री कुलपतिवर्याः तान् निवेदये यद् भवन्तः आधिक्ष्योद्बोधनेन अस्मान् उपकुर्वन्तु। आचार्य जी। धन्यवादः अखिलेशः, मन्मित्रं एतस्य कार्यक्रमस्य संयोजकः। अस्माकं निमन्त्रणं स्वीकृत्य अत्र उपस्थाय मुखं व्याकरणं स्मृतम् इति विषयम् अधिकृत्य बहु उत्तमतया विषयप्रतिपादनं कृतवन्तः अस्मद्मित्रं पङ्कजव्यासमहोदयः। अनन्तरम् अत्र उपविष्टाः मद्विश्वविद्यालयस्य अन्ये प्राध्यापकाः, अनन्तरम् अत्र उपस्थिताः सर्वे मम संस्कृतानुरागिणः मित्राणि। यदा वस्तुतः पङ्कजव्याससदृशजनाः अत्यन्त विरलाः, कारणं व्याकरणशास्त्रे अत्यन्त उन्नतपरीक्षा नाम तेनालीपरीक्षाम् उत्तीर्ण अङ्गुलीपरिमितेषु अन्यतमः अस्ति पङ्कजः इति अस्माकं वस्तुतः अभिमानस्य विषयः। तर्हि मम इच्छा आसीत् पङ्कजस्य मुखात् वयं शृणुमः अद्य इति, कारणं एते व्याकरणशास्त्रे आधिकारिकजनाः एते यदि प्रतिपादयन्ति तत्र पुनः अन्यत् किमपि नास्ति, तद् सील्ड् भवति, तद् पुनः तस्य उपरि किमपि चर्चा नास्ति। मुखं व्याकरणं स्मृतम् इति मम विषयस्य वस्तुतः मम मनसि आशयः आसीत् मुखे व्याकरणम् इत्येव आसीत्। तद् भवता सम्यक् प्रतिपादितं, कारणं मुखं व्याकरणम् इति सत्यमेव, तर्हि तत्रापि विशेषतया व्याकरणं मुखे भवतु, तत् केवलं पुस्तके न भवतु, केवलं ग्रन्थेषु न भवतु इति अस्माकम् आशयः आसीत् वस्तुतः। तं विषयं भवान् अत्यन्त उचितरीत्या अनन्तरम् आकर्षकरूपेण अत्र प्रतिपादितवान् इति अस्माकम् आनन्दः। एवमस्ति, व्याकरणम् इति श्रुत्वा एव एवं विद्यालयेषु महाविद्यालयेषु सर्वत्र काचित् नीरसता कुत्रचित् जायते इति अहमपि अनुभूतवान् अस्मि। तस्य कारणं भाषाम् अनभ्यस्य आदौ एव लघुसिद्धान्तकौमुदी तादृशग्रन्थानाम् अध्ययनं भवन्ति, भाषां न जानन्ति,
परन्तु तदनन्तरं व्याकरणं पठितुं गच्छन्ति। या भाषा मुखे नास्ति तस्याः भाषायाः व्याकरणम् इत्युक्ते तद् वस्तुतः अत्यन्तं नीरसाजनकं स्यात् इति तत्र संशयलेशोऽपि न। तत्र न शिक्षकस्य दोषः न छात्रस्य दोषः, व्यवस्थायाः दोषः। एषः व्यवस्थायाः एषः दोषः। किमर्थम् इत्युक्ते वयं एते शब्दाः वस्तुतः व्यावहारिकाः शब्दाः संस्कृते सन्ति। संस्कृतम् एवं व्यावहारिकी आसीत् इति गत 200 वर्षेभ्यः वयं तु न वदामः वर्गेषु। गत मिनिमम् 200 वर्षेभ्यः केवलं पुस्तकस्थव्याकरणमेव अस्माकम् अस्ति। तत् केवलं परीक्षोपयोगि मात्रम् अहं वदामि। यदा 5 प्रकरणानि एक परीक्षानिमित्तम् आवश्यकं चेत् तत्र किं भवति 100% क्वेश्चन्स् ऑप्शनल भवति। अर्थात् यदा 100 गुणानां परीक्षा भवति चेत् 100 गुणानां पुनः इतोपि भवति, तत्र प्रश्नः भवति। तेन कारणेन यदि भवतां 4 प्रकरणानि पठनीयानि तर्हि प्रकरणद्वयेन एष एकः 90-95 मार्क्स् स्वीकर्तुं शक्नोति। तत्रापि पुनः बहु आप्शन्स् सन्ति। तत्रापि शिक्षकाणां दानं भवति मार्क्, कारणं मम विभागे मार्क् अङ्कन्यूनता न भवेत् इति कृत्वा तत्रापि योगदानम्। अंगन एवं भिन्न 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 कारणेन छात्राः उत्तीर्णाः भवन्ति। अन्ततो गत्वा व्याकरणं केवलं पुस्तकमात्रे भवति। व्यावहारिकाः शब्दाः तेषां परिचयः एव न भवति। अत्र पङ्कजेन केषाञ्चन शब्दानाम् अत्र परिचयः प्रतिपादितः। एवम् असङ्ख्यशब्दाः यदा वयं समासप्रकरणं पश्यामः तत्र कति शब्दाः गृहसम्बन्धाः शब्दाः, सामान्यव्यावहारिकशब्दाः, कृषिसम्बद्धाः शब्दाः, वाणिज्यशब्दाः, अनन्तरं लोकव्यवहारे अन्ये सन्ति यथा पात्रे समिताः इत्यादि शब्दाः। यदि किमर्थम् उपहासादिशब्दाः सर्वमस्ति। संस्कृते किं नास्ति तत्र तादृशलोकव्यवहारे ये प्रसङ्गाः जीवने भवन्ति तस्य कृते आवश्यकानां सर्वेषामपि शब्दानां सङ्ग्रहः सर्वत्र अस्ति। परन्तु वयं तस्मिन् विषये अधिकं जागरूकाः न। तेन कारणेन बहुभ्यः वर्षेभ्यः एषा भाषा मुखे नास्ति। तर्हि इदानीं मुखे व्याकरणं स्मर्तव्यं, मुखे व्याकरणमिति स्मर्तव्यमिति कालः आगतः। तदा अस्माभिः सर्वैः संस्कृतज्ञैः भिन्न भिन्न कारणानि सन्ति। तेषां कारणानां परिहारः करणीयः एव भवति। तत्र एकविधं कारणं नास्ति। ऐतिहासिकानि कारणानि भवन्ति, सामाजिकानि कारणानि भवन्ति, वैयक्तिककारणानि भवन्ति। संस्कृतस्य यदा मुखात् संस्कृतस्य किम् अभावस्य कारणानि बहूनि सन्ति। तद् वस्तुतः परिहर्तव्यं भवति। मुखे व्याकरणम् आनेतुम् उपायः नाम वक्तव्यमित्येव अस्ति, अन्य उपायः नास्ति। बहवः संस्कृतविषये तदेव वदन्ति, अरे अहं कथं करोमि किमपि नास्ति। अद्य प्रातःकाले मया निश्चयः करणीयः, अद्य आरभ्य अहं संस्कृतेनैव वदामि इति। अभवत् तत् कार्यं सिद्धं, परन्तु जनाः न कुर्वन्ति। बहूनि कारणानि सन्ति इति तु सत्यं नास्ति इति अहं न वदामि। कारणं भिन्न भिन्न गत 300 वर्षाणाम् इतिहासः नाम तद् वस्तुतः अत्यन्तभयानकमासीत्, नास्ति इति न। कारण सर्वविध प्रयोगाः अस्माकम् उपरि जाताः। तत्र राजकीयं वा भवतु, अन्यथा तत्र संस्कृतेतरभाषाणाम् आश्रयणं वा भवतु, राजाश्रयस्य अभावः वा भवतु, वैदेशिकानाम् आक्रमणं वा भवतु, भारतीयविश्वविद्यालयानां गुरुकुलानां ग्रन्थालयानां च नाशनं वा भवतु। एवम् ऐतिहासिकानि कारणानि बहूनि, सामाजिकानि कारणानि। तत्परन्तु इदानीं यदा एकस्मिन् कालखण्डे स्त्रीणाम् अध्ययनं मा भवतु इति आसीत्, इदानीं तत्तु नास्ति। इदानीं संस्कृतविश्वविद्यालयेषु अधिकतया बालिकाः एव पठन्ति। स कालः परिवर्तितः। एवं स्पृश्य इत्यादि वैयक्तिककारणानि। परन्तु इदानीं तत्सर्वं किमपि नास्ति। इदानीं सर्वम् अस्मद् अधीनमस्ति, अस्माकं हस्ते अस्ति। केवलं तस्य विनियोगः करणीयः, प्रयोगः करणीयः। तर्हि संस्कृते वर्तमानानां पूर्वं यदा उपयोगे ये प्रयुक्तानां शब्दानां पुनरानयनं, तदर्थम् एकैकेनापि शब्दसङ्ग्रहणं करणीयं भवति। यदा वयं लेस् लगेज मोर कंफर्टेबल इति इदानीं चलति।
लेस् लगेज मोर कंफर्टेबल इति वदति खलु पंच यदा किंचित शतशब्दाः सन्ति तदुपयुज्य कथंचित् कालक्षेपं कुर्मः कार्यं समापयामः इति न इदानीम् एकैकेन किं करणीयं भवति अस्माभिः तत्र नवीनानां शब्दानाम् इति वस्तुतः मम प्रयोगः योग्यः नास्ति पुरातनानां शब्दानां नवीनतया प्रयोगः करणीयः तादृशान् शब्दान् आनीय अस्माभिः बुद्ध्या प्रयोगं कृत्वा अरे भवन्तः जानन्तु आश्चर्यम् एतद् यदा गत्यर्थक उपशतधातवः सन्ति गत्यर्थे वयं यदा मिनिमम तो 70 पर्यन्तं धातवः तु भवन्ति एव तर्हि गत्यर्थक कति धातूनां वयं प्रयोगं कुर्मः कति धातून् वयं जानीमः इदानीम् अत्यधिकं 5 अथवा 6 अथवा 7 अत्यधिकं ततोपि अग्रे गच्छति चेत् 10 पर्यन्तम् अन्ये सर्वे धातवः कुत्र सन्ति केवलं धातुपाठे विश्रान्तिं कुर्वन्ति धातुपाठे निद्रा तर्हि अस्माभिः तद् एकैकस्य सूक्ष्मस्य भावस्यापि आविष्काराय तत्र शब्दाः सन्ति क्रियापदानि सन्ति नामरूपाणि सन्ति तदर्थमेव भगवता पाणिनिना कृदन्तप्रकरणं तद्धितप्रकरणं च कृतमस्ति एकैकं भावमपि तत्र एकैकेन पदेन वयं प्रदर्शयितुं शक्नुमः परन्तु किं दौर्भाग्यम् इत्युक्ते एतत् सर्वत्र लेस् लगेज मोर कंफर्टेबल इति सिद्धान्तम् अस्माकं जीवने आगतं तेन कारणेन नवीन शब्दानां चयनाय नवीन शब्दानां विषये चिन्तनाय वयम् अधिकं समयं वयं न दद्मः इति कश्चन कालस्य वैशिष्ट्यम् एतत् अहं दोषः इति न वदामि दोषः इति किमर्थं कस्यापि दोषः एषः तु कालस्य वैशिष्ट्यमस्ति तद् कदाचिदेवं भवति एककालः परन्तु भारतीयानाम् अस्माकं कालचिन्तनं नाम चाक्रिकरीत्या अस्ति तेन कारणेन मम तत्र आशंका नास्ति किमर्थम् इतिहासः अस्माकं चाक्रिकरीत्या अस्ति वयम् इतिहासस्य चिन्तनं वयं कथं कृतवन्तः यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् इति चाक्रिकं चिन्तनमस्ति अस्माकं हॉरिजॉन्टल चिन्तनं नास्ति यदा वयं सर्कल इव चिन्तनं कुर्मः यदा कश्चन कालः किञ्चित् अधः आगच्छति चेत् पुनः किञ्चित् अग्रे पुनः उपरि आगच्छति एवं चक्रारपङ्क्तिः इव तद्भवति एव तेन आशंकायाः कोऽपि विषयः सद्य नास्ति वयम् इदानीम् अस्मिन् काले अस्मिन् महद् अनुकूले काले वयं जीवामः सर्वत्र संस्कृतस्य सम्भाषणाय संस्कृतप्रयोगाय अवसरः इदानीं सर्वत्र भवति तेन कारणेन कापि चिन्ता नास्ति तर्हि अस्मिन् समये अस्माभिः एतत् करणीयं शब्दसङ्ग्रहणं करणीयम् इति मम मुखं व्याकरणं स्मृतम् इत्यत्र मम सर्वदा मम स्ट्रेस् पायिण्ट् इति किमस्ति इत्युक्ते मम आधारबिन्दुः चर्चायाः अस्माभिः शब्दकोशनिर्माणं करणीयं शब्दानां बैंक इति वयं वदामः खलु यदा वयं वर्ड बैंक इति भवति वर्ल्ड बैंक नास्ति वर्ड बैंक इति भवति अर्थात् शब्दानां कोशः शब्दानां संग्रहः उपविश्य द्रष्टव्यं मम एषः भावः मया आविष्करणीयः तर्हि तस्य कृते कः शब्दः मया एतस्य क्रियायाः एतस्य मया भावस्य आख्यानम् इत्युक्ते क्रियायाः आख्यानं करणीयं तर्हि तस्य योग्या क्रिया का योग्यं क्रियापदं किं तत्र योग्यः धातुः कः इति किञ्चित् सूक्ष्मेक्षिकया वयं पश्यामः चेत् वयम् अत्र ये शब्दाः नितान्तनिद्रायां धातुपाठे सन्ति अथवा अमरकोशे सन्ति तादृशानां शब्दानामपि वयं लोके कोइन वैल्यू इति वदति कोइन वैल्यू इति भवति सर्वदा शब्दानां प्रयोगः नास्ति चेत् तस्य वैल्यू न भवति यदा एकदिनं प्रधानमन्त्रिणा उक्तं श्वः आरभ्य 1000 रूप्यकाणां नोट् वैलिड् नास्ति इति तदनन्तरम् इदानीं भवतः कोशे 1000 रूप्यकाणाम् एकं नोट् अस्ति चेत् तस्य किमपि वैल्यू नास्ति तत् केवलं भवतः आनन्दमात्रं कोशे 100 रूप्यकाणां 1000 रूप्यकाणां नोट् अस्ति इति एवमेवं शब्दानां विषयेपि एवमेवम् अस्ति तस्य प्रयोगः यदि नास्ति तर्हि तस्य कोइन वैल्यू न भवति यदा तत्र करेन्सी इति वदति खलु करेन्सी इति वदति तस्य प्रवाहः भवति चेदेव शब्दानां शक्तिः भवति अन्यथा भवान् किं कथयति इति अहमपि न अवगच्छामि अहं किं कथयामि इति भवन्तः अपि अवगन्तुं न शक्नुवन्ति तस्मात् शब्दानां सङ्ग्रहः नवीनानां शब्दानां योजनम् अनन्तरं तस्य प्रयोगः
इति एतादृशकार्याणि वयं कुर्मः चेत् यदा मुखं व्याकरणं स्मृतम् इति वा मुखे व्याकरणम् इति पदम् इति कार्यं वयं सम्पादयितुं शक्नुमः। तदर्थम् एतद् व्याख्यानं पङ्कजेन कृतमत्र तद् व्याख्यानम् अस्माकम् उपकाराय भवेत् इति अहं विश्वसिमि। तदर्थं पङ्कज महोदयाय धन्यवादाः। भवन्तः ये अत्र उपविष्टाः सर्वेषां कृते अभिनन्दनानि। कारणम् एतादृश व्याख्यानसमये भवन्तः आगत्य उपविश्य तत् शृण्वन्ति इति अस्मिन् क्षेत्रे वस्तुतः आनन्दस्य विषयः एषः। महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालय पक्षतः सर्वेभ्यः अभिनन्दनानि च वितीर्य अहं मम वाक्यद्वयम् अत्र समापयामि। जयतु संस्कृतं, जयतु भारतम्। हरि ओम। धन्याः वयम् उपकृताश्च आशीर्वचोभिः। अथ धन्यवाद ज्ञापनार्थम् अहं विश्वविद्यालयस्य आचार्यः श्री अमित शर्मा महाभागः तं निवेदये धन्यवादां प्रस्तौतु। अमित शर्मा। आमां। हरि ओम। श्रूयते सर्वैः? विनोद जी जरा मेरा वीडियो स्टार्ट करिए। जी श्रूयते महोदय। श्रूयते, वदतु। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायको। अद्य वयम् अमन्दम् आनन्दम् अनुभवामः यत् अस्माकं प्रार्थनां समङ्गीकृत्य अत्र ऑनलाइन कार्यक्रमे अस्माभिः सम्प्राप्ताः सन्ति शब्दशास्त्रमर्मज्ञाः वाग्वैभवसम्पन्नाः शास्त्राभ्यासप्रथितयशस्काः राष्ट्रीयसंस्कृतविद्यापीठस्य सहाचार्याः अस्माकं ज्येष्ठाः गुरुकल्पाः आदरणीयाः डॉक्टर पंकज कुमार व्यास महोदयाः। आचार्यैः मुखं व्याकरणं स्मृतम् इति विषयम् अभिलक्ष्य वैदुष्यपूर्णं पाण्डित्यपूर्णं च अत्र व्याख्यानम् अस्माभिः प्रदत्तम् अस्माकं कृते। वस्तुगत्या अत्र मम यदा अहं सिद्धान्तकौमुदीम् अधीयानः आसं बाल्यकाले ततः एकं सूत्रमासीत्, सूत्रं कृच्छगहनयो कषः तस्य भट्टोजिदीक्षः उदाहरणं प्रादात् कष्टं व्याकरणं। तस्यापि इदानीम् अत्र चर्चा कृता। कष्टं शास्त्रं तस्य विपरीत एकं प्रत्युदाहरणमपि दत्तं कष्टं व्याकरणं। परञ्च अस्माकं कुलपतिवर्ये यदुक्तं तत् सत्यं। सा भाषा या मुखे नास्ति, यदि तस्याः भाषायादि व्याकरणम् अधीते तदा तु कष्टा एव, अतः सत्यं। परञ्च तादृशं व्याख्यानम् अस्माकं कृते अत्र प्रदत्तम्। अतः आचार्याणां चरणकमलयोः प्रणामाञ्जलिं विनिवेद्य कार्तज्ञं बिभर्मि भूयो भूयः अभिनन्दनामि। तदनन्तरम् अस्ति अस्माकं कृते महत् गौरवस्य विषयः। अस्माकं सर्वेषां महत्पुण्येन तथा च महाकालस्य कृपया च अत्र अस्माभिः कुलपतिरूपेण अत्र सम्प्राप्ताः सन्ति महान्तः वैयाकरणाः। किं ब्रूमः एतेषां विषये? सौजन्य कारुण्य वात्सल्य त्रिवेणी प्रश्नाताः। यदा आदौ श्रुतं कि आचार्याः अत्र समागताः एवञ्च वेद व्याकरण विषयस्य तत्र पण्डिताः सन्ति, तदा किञ्चित् मनसि भीतिः आसीत्। ओहो, वस्तुगत्या अहं तत्रैव तस्मिन्नेव विभागे किं वा तर्जयन्ति अस्मान् ताडयन्ति वा, परञ्च तथा नास्ति। अत्यन्तः सरलाः सन्ति अस्माकं कुलपतिवर्याः। एवञ्च तथापि नास्ति, प्रशासने एषाम् आचार्याणां निगूढा मतिः वर्तते। अत्र विश्वविद्यालये नाम प्रायः किं भवति, यदा रात्रौ वयं शयनं कुर्मः तदा चिन्तयामः श्वः तत्र किं टास्क् भविष्यति इति केऽपि न अवगच्छन्ति, न जानन्ति। अतः एतादृशानां कुलपतिवर्याणामपि चरणकमलयोः स्वकीयां प्रणतिततिं विनिवेद्य भूयो भूयः कृतज्ञतां समर्पयामि। एवञ्च अस्य कार्यक्रमस्य मुख्यसञ्चालकाः सन्ति अस्माकं गुरुकल्पाः, सहृदयचेतसाः, निर्मत्सराः, वैयाकरणकेसरिणाः, ज्येष्ठाः, शास्त्रकलानिधि इत्युपाधिनाः विभूषिताः आचार्याः डॉक्टर अखिलेश कुमार द्विवेदी महाभागाः। तेभ्योऽपि अनन्ताः धन्यवादाः मया समर्प्यन्ते। अन्तिमे ये नाम वस्तुगत्या अस्माकं मित्राणि सन्ति पतञ्जलि कुमार महाभागाः,
एवञ्च विनोद कुमार पांडे महाभागाः एवञ्च विश्वविद्यालयस्य समेपि आचार्याः श्रोतारश्च एवञ्च नाम विभिन्न संस्थाभ्यः अत्र समागताः सन्ति। अस्माकं मित्रं श्याम सुंदर शर्मा महोदयाः अन्येपि शोधछात्राः आचार्याः तान् सर्वान् अभिवन्द्य कृतज्ञतां विनिवेद्य भगवन्तं महाकालं स्मारं स्मारम् अहं विरमामि। धन्यवादाः। धन्यवादाः। सर्वे केनचिदुक्तं कि कष्टं व्याकरणं तदा उत्तरयति कश्चन आचार्यः समुद्रवद व्याकरणं महेश्वरी तदर्ध कुंभोधरणं बृहस्पतौ तदभाग भागाच्च शतं पुरंदरे कुशाग बिंदुत पतितं हि पाणिनौ। यदि सरलं व्याकरणम् इति इच्छति तर्हि पाणिनीयं व्याकरणं पठतु। अस्तु, किमधिकं न ब्रूमहे। अत्र समुपस्थितानां समेषां पौनः पुण्येन आधर्मण्यं विभर्मि तत्र कल्याणमन्त्रेण कार्यक्रमं समापयामः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। सर्वेषां कृते सादरं नमांसि। सर्वेभ्यः नमः।